तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एतावत्पर्यन्तम् अध्येतेषु अपत्याधिकारप्रकरणे अपत्यादिविकारान्तार्थसाधारणप्रत्ययाः इति इदं लघुप्रकरणं समाप्तम्। तत्र समर्थानां प्रथमाद्वा इति अधिकारसूत्रं, प्राग्दिव्यतोण् इत्यपि अधिकारसूत्रं, पुनः अश्वपत्यादिभ्यश्च इति अण्विधायकं सूत्रं, तद्धितेष्वचामादेः इति आदिवृद्धिविधायकं सूत्रं, किति च इति आदिवृद्धिविधायकं सूत्रं, दित्यदित्यादित्यपत्युत्तरपदान्यः इति अणः अपवादत्वेन ण्यप्रत्ययविधायकं सूत्रम्। एवमेव अग्रे कानिचन वार्तिकानि तत्र यमाच्च इति काशिकोक्तं वाक्यं, पृथिव्या ञाञौ इति वार्तिकं, देवाद्यजनौ इति वार्तिकं, बहिषष्टिलोपो यञ्च ईकक्च इति वार्तिकं, स्थाम्नोकारः भवार्थे तु लुग्वाच्यः इति वार्तिकं, लोम्नोपत्येषु बहुष्वकारः इति वार्तिकं, सर्वत्र गोरजादिप्रसङ्गे यत् इति वार्तिकम्, उत्सादिभ्योऽन्यति सूत्रम्, अग्निकलिभ्यां ढग् वक्तव्यः इति वार्तिकम्। एवं रूपेण तत्र कानिचन सूत्राणि, कानिचन वार्तिकानि अस्मिन् प्रकरणे उक्तानि। ततः परं तत्र अपत्याधिकारप्रकरणम् इति आरभ्यते। स्त्रीपुंसाभ्यां नञ्स्नञौ भवनात् इति सूत्रम्। स्त्रीपुंसाभ्यां नञ्स्नञौ भवनात्, धान्यानां भवने इत्यतः प्रागर्थेषु स्त्रीपुंसाभ्यां क्रमात् नञ्स्नञौ स्तः। स्त्रैणः पौंस्नः वत्यर्थेन स्त्रीपुंवच्च इति ज्ञापकात् स्त्रीवत् पुंवत् इति। एतावत् मूलमस्ति अस्य सूत्रस्य। स्त्रीपुंसाभ्यां नञ्स्नञौ भवनात् इति पदत्रयमस्ति। स्त्रीपुंसाभ्याम् इत्युक्ते स्त्री च पुमांश्च स्त्रीपुंसौ, ताभ्यां स्त्रीपुंसाभ्याम् इति द्वन्द्वसमासः। नञ्च स्नञ्च नञ्स्नजौ इति द्वन्द्वसमासः। भवनात्, भवनात् इत्युक्ते धान्यानां भवने क्षेत्रे इति, तस्मात् प्राग् इत्यर्थः, भवनात् प्राक्। एवम् अत्र नञ्स्नजौ प्रत्ययौ विशिष्टौ उक्तौ, अतः अण् प्रत्ययः अत्र न भवति। इदानीं प्राग्दिव्यतोऽण् इति सूत्रात् प्राग् इति अनुवर्तते, अतः भवनात् इति। इदानीं बालमनोरमां पश्यामः। स्त्री अथ अपत्याधिकारो निरूप्यते। स्त्रीपुंसाभ्यां भवनशब्देन धान्यानां भवने क्षेत्रे खञ् इति सूत्रं विवक्षितम्। तस्मात् प्राक्, भवनात् प्राक्। अत्र प्राग् इति कथं लभ्यते
इत्युक्ते प्राग्दिव्यतोऽण् इति सूत्रात् प्राग् इति अनुवृत्तम्, प्राग् इति अनुवर्तते। अतः भवनात् प्राक् नाम धान्यानां भवने क्षेत्रे खञ् इति सूत्रात् पूर्वम् एतस्य सूत्रस्य व्याप्तिः वर्तते। अष्टाध्यायः। तदाह धान्यानां भवने इति स्त्रीपुंसाभ्यां, स्त्री च पुमांश्च स्त्रीपुंसौ इति उक्तम्। स्त्रीपुंसौ इति कथं भवति? तत्र स्त्रीपुंसाभ्याम् इति तत्र रामाभ्याम् इतिवत् कृतं। वस्तुतः पुंसशब्दः पुमान् पुमांसौ पुंसः पुमांसः पुंसः पुंसा पुंभ्यां, पुंभ्याम् इति द्विवचने भवेत्। पुंसाभ्याम् इति कथं भवति इति चेत् तत्र अचतुर विचतुर स्त्री पुंस धेन्वनडुहर्क्साम वाङ्मनसाक्षि भ्रुवदारगवोर्वष्ठ दारगवोर्वष्ठिव इत्यादि सूत्रेण स्त्री पुंस इति अच् प्रत्ययान्त शब्दः तत्र निपातितः। अचतुर विचतुर स्त्री पुंस, अचतुरः विचतुरः स्त्री पुंसौ स्त्री पुंसः एवं रूपेण स्त्री पुंसम् अथवा स्त्री पुंसौ एवं रूपेण तत्र अच् प्रत्ययान्त शब्दः निपातितो वर्तते, येन स्त्रीपुंसाभ्याम् इति रामाभ्याम् इतिवत् सिद्धम्। अन्यथा स्त्रीपुंभ्याम् इति वक्तव्यम्, स्त्रीपुंसाभ्याम् इति न भवेत्। अतः पुंसशब्दात् स्त्रीपुंसशब्दात् अच् प्रत्यये स्त्रीपुंस इति अकारान्त शब्दः जातः। तदा द्विवचने पञ्चमी द्विवचने रामाभ्याम् इतिवत् स्त्रीपुंसाभ्याम् इति शब्दः सिद्ध्यति। अचतुर इति अच् स्त्रीशब्दात् पुंसशब्दाच्च इत्यर्थः। स्त्रीशब्दात् पुंसशब्दाच्च अच् प्रत्ययो भवति इत्यर्थः। तदा तत्र स्त्रीपुंसौ इति शब्दः निष्पद्यते, येन पञ्चमी द्विवचने स्त्रीपुंसाभ्यां नाम स्त्रीशब्दात् पुंसशब्दाच्च क्रमेण नञ् स्नञौ प्रत्ययो भवतः। केषु अर्थेषु इति चेत् धान्यानां भवने क्षेत्रे इति सूत्रात् पूर्वं यावन्तः अर्थाः सन्ति तेषु अर्थेषु अनेन सूत्रेण स्त्रीशब्दात् नञ् प्रत्ययः पुंसशब्दात् स्नञ् प्रत्ययः इति क्रमेण द्वौ प्रत्ययौ भवतः। क्रमेण नाम स्त्रीशब्दात् नञ् पुंसशब्दात् स्नञ् एवमेव यथासङ्ख्यम् अनुदेशः समानम्। अत एव क्रमाद् इति लिखितम्। धान्यानां भवने क्षेत्रे इत्यतः प्रागर्थेषु स्त्रीपुंसाभ्यां क्रमात्, नो चेत् विपरीततयापि भवेत्। अतः स्त्रीपुंसाभ्यां क्रमात् नञ्स्तनौ स्तः। अतः स्त्रैणः इति रूपं। स्त्रैणः स्त्रियाः अपत्यम् अथवा स्त्रीषु भवः, स्त्रीणां समूहः स्त्रियां जातः एवं रूपेण तत्र धान्यानां भवने क्षेत्रे इत्यतः प्राग् यावन्तः अर्थाः सन्ति तेषु अर्थेषु एतौ भवतः इति उक्तम्। अतः स्त्रीशब्दात् इदानीम् अण् प्रत्ययो नञ् प्रत्ययो भवति। अ, स्त्री स्त्रियाः अपत्यम् इत्यादि। अतः स्त्री ङस् नञ्, स्त्री ङस् नञ् इति अलौकिकविग्रहः। स्त्री ङस् नञ् कृतध्यतसमासाश्च प्रातिपदिकसंज्ञा सुपो धातु प्रातिपदिकयोः सुपः लुक् स्त्री नञ् इति अस्ति। स्त्री नञ्, नञ् इत्यत्र ञकारस्य हलन्त्यं तस्य लोपः स्त्री न इति अस्ति। इदानीम् आदिवृद्धौ स्त्रै, स्त्रै इति जातं। स्त्री आसीत् स्त्रै इति जातं। स्त्रै न अट्कुप्पाङ् विवाहेपि इति णत्वे स्त्रैण इति जातं। स्त्रैण। इदानीं
प्रातिपदिकत्वात् विभक्तिकार्ये पुल्लिङ्गे स्त्रैणः इति भवति। नाम स्त्रीणाम् अपत्यं, स्त्रियाः अपत्यं पुमान् अथवा स्त्रीणां समूहः एवं रूपेण विग्रहः कर्तुं शक्यः। स्त्रियाः अपत्यं, स्त्रीषु भवः, स्त्रीणां समूहः इत्यादि विग्रहः। नञ् प्रत्ययः, स्त्री शब्दात् नञ् प्रत्ययः, आदिवृद्धिः णत्वम् इति स्त्रैणः इति निष्पन्नम्। अनन्तरं पौंस्नः इति अस्ति। पौंस्नः इति कथं? पुंसः, पुंसः अपत्यम् अथवा पुंसी भवः अथवा पुंसां समूहः इत्यादि विग्रहः कर्तुं शक्यः। पुंस शब्दात् स्नञ् प्रत्ययः। पुंस स्नञ्, पुंस नाम पुंसः अपत्यं पुमान् इति। पुंस ङस् स्नञ्, पुंस ङस् स्नञ्। तत्र पुंस ङस् स्नञ् इति अलौकिकविग्रहे तत्समासाश्च प्रातिसंज्ञायां सुपोधातुप्रातिपदिकयोः इति सुपः लुकि पुंस स्नञ् इति वर्तते। इदानीं स्नञ् इति नकारस्य हलन्त्यं तस्य लोपः पुंस स्न इति वर्तते। पुंस स्न। इदानीम् आदिवृद्धौ पौंस, पौंस स्न इति अस्ति। पौंस स्न। इदानीं तत्र पौंस स्न इत्यत्र संयोगः अस्ति। पौंस संयोगान्तस्य लोपः इति सूत्रेण पौंस स्न इत्यवस्थायां पौंस इति सकारस्य लोपः। संयोगान्तस्य लोपः, संयोगान्तं यत् पदं पौंस इति पदं, संयोगान्तं पदं तस्य लोपः स्यात्, नाम सकारस्य लोपो भवति। इदानीं पौंस इति कथं पदं? तद्धितान्तं पदं तु पौंस स्न खलु। अत्र पौंस इति कथं पदं भवति इति चेत् तत्र पदसंज्ञानिमित्तं केवलं सुप्तिङन्तं पदमिति न, स्वादिषु असर्वनामस्थाने इति सूत्रमपि अस्ति। स्वादिषु असर्वनामस्थाने, कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं पदसंज्ञं स्यात् इति उक्तम्। इदानीम् अत्र पौंस स्न इत्यवस्थायां तत्र स्वादि, स्वादिप्रत्यये तत्र अयमपि प्रत्ययः आगच्छति। स्नञ् इति प्रत्ययः, तद्धितप्रत्ययोपि आगच्छति। स्वादि इति उरप्रभृतिभिः कप् तावत्पर्यन्तम् अस्ति। अतः स्वादिप्रत्ययेषु स्नञ् आगच्छति। कप्रत्ययावधिषु इति उक्तम्। उरः प्रभृतिभ्यः कप् तावत्पर्यन्तम्। अतः तन्मध्येव स्वादिमारभ्य कप् पर्यन्तं तन्मध्ये अयमपि प्रत्ययः अस्ति, स्नञ् तद्धितप्रत्ययः। अतः स्वादिषु असर्वनामस्थानेषु कप्रत्ययावधिषु असर्वनामस्थानम् एतदस्ति। सर्वनामस्थानप्रत्ययः नास्ति एव। सर्वनामस्थानप्रत्ययः कः भवति? सु औ जस् अम् औट् इति सुडनपुंसकस्य इति स्वादिपञ्चवचनानि सर्वनामस्थानसंज्ञानि स्युः। अतः ते केवलं पञ्चप्रत्ययाः सर्वनामस्थानसंज्ञकाः भवन्ति। तदतिरिच्य अन्ये ये शब्दाः, ये प्रत्ययाः सन्ति ते सर्वेपि असर्वनामस्थानप्रत्ययाः। अतः अत्र स्तन् प्रत्ययः अपि असर्वनामस्थानप्रत्ययः अस्ति। अतः पौंस् स्न इत्यवस्थायाम् इदानीं स्वादिषु कप्रत्ययावधिषु असर्वनामस्थानेषु परतः पूर्वम् इत्युक्ते पौंस् इति पूर्वं पदसंज्ञं भवति। पदसंज्ञा भवति चेत् संयोगान्तं यत् पदं तदन्तस्य लोपः। संयोगान्तम् अत्र इदानीं पौंस् इति अनुस्वारः अस्ति, नकारः अपि अस्ति, सकारः अपि अस्ति। अतः अयं संयोगः। संयोगः हलोऽनन्तरा संयोगः। यतोहि अयोगवाहानां शर्षोपदेशः अविशेषेण उपदेशः इति अस्ति। अतः पौंस् इति तत्र अनुस्वारः अपि हल्त्वेन स्वीकर्तुं शक्यते। अतः तत्र संयोगः अस्ति, हलोऽनन्तरा संयोगः। संयोगः अस्ति पौंस् इत्यत्र अन्ते, नाम संयोगः अन्ते वर्तते। अतः अन्तिमस्य सकारस्य लोपो भवति। अतः पौ स्न, पौ नाम सकारो गतः, प्रातिपदिकस्य सकारः गतः, तर्हि पौंस् पौ अग्रे स्न इति अस्ति। मेलयन्तु पौंस्न इति। इदानीं पौंस्न
अग्रे तद्धितान्त तत्परादिसंज्ञायां विभक्तिकार्ये पौंस्नः इति रूपम् पौंस्नः पुंसः अपत्यं पौंस्नः पुंसः अपत्यं पुमान् पौंस्नः इति रूपं भवति। इदानीं बालमनोरमायां पुंसः अपत्यं पुंसि भवः पुंसां समूहः इत्यादि विग्रहः पुंस शब्दात् स्ननि स्वादिषु इति पदत्वात् स्वादिषु सर्वनामस्थाने स्वादिष्वसर्वनामस्थाने इति सूत्रेण पदसंज्ञायां संयोगान्तलोपः आदिवृद्धिः संयोगान्तलोपो भवति आदिवृद्धिश्च भवति पौंस्न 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 इति रूपम् प्रत्ययसकारस्तु श्रूयते। इदानीं पुंस् स्नञ् इति अस्ति खलु सकारद्वयमस्ति तर्हि कस्य सकारस्य लोपः इति प्रश्ने तत्र पुंस् इति प्रातिपदिकसकारः यः अस्ति तस्यैव लोपः न तु प्रत्ययस्य। अतः प्रत्ययसकारस्तु श्रूयते एव प्रातिपदिकसकारः गतः संयोगान्तस्य लोपः इति सूत्रेण तत्र पौंस् इति सकारः गतः अस्ति उभाभ्यामपि नञ् प्रत्ययस्यैव विधौ तु पुंसः सकारस्य संयोगान्तलोपे पुन्न इति स्यादिति भावः। इदानीं पौंस् स्न इति अस्ति नाम पुंस् स्न पुंस् इत्यत्रापि सकारः अस्ति स्नञ् इत्यत्रापि सकारः अस्ति तत्र पुंस् शब्दात् पुनः स्नञ् किमर्थं स्नञ् प्रत्ययः किमर्थः यतो पुंस् इत्यत्र सकारः अस्ति एव खलु तर्हि पुंस् नञ् इति स्त्रीपुंसाभ्यां नञ् भवनात् इति पर्याप्तं खलु नञ् स्नजौ इति किमर्थं नञ् इति प्रत्ययेनैव स्त्रैणः इत्यपि सिद्ध्यति पुंस् न पौंस्न इति पौंस्नः इति अभीष्टमपि रूपं सिद्ध्यति खलु इति चेत् तत्र उच्यते यदि पुंस् शब्दात् नञ् क्रियेत तर्हि किं भवति पुंस् न इति भवति। इदानीं तत्र आदिवृद्धौ पौंस् न इदानीं संयोगान्तस्य लोपे सकारस्य लोपे पौ न पौन्न अथवा आदिवृद्धेः पूर्वं चेत् पुं न पुन्न नाम अनुस्वारस्य परसवर्ण इति परसवर्णे तर्हि पुन्न इति रूपं स्यात् कनिष्ठं स्यात्। अतः किमुक्तं स्नञ् इति सकारः अपि उक्तः नाम पुंस् शब्दात् स्नञ् प्रत्ययो भवति न तु नञ् प्रत्ययः इति एवं तत्र विचारः। अनन्तरं तत्त्वबोधिन्यां स्त्रीपुंसाभ्यां प्राग् इत्यनुवर्तते प्राग् नाम भवनात् प्राग् इति अनुवर्तते तदाह प्रागर्थेष्विति प्रागर्थेष्विति पौंस्न इति इह स्वादिष्वसर्वनामस्थाने इति पदत्वात् संयोगान्तलोपेन पुंसः सस्य निवृत्तावपि प्रत्ययसकारः श्रूयेत एव इह नाम अस्मिन् उदाहरणे स्वादिषु असर्वनामस्थाने इति पदत्वात् संयोगान्तलोपेन पुंस् इति प्रातिपदिकस्य सकारस्य निवृत्तावपि नाम पुंस् इत्यत्र सकारस्य संयोगान्तस्य लोपः इति लोपे कृतेपि तत्र प्रत्ययसकारः श्रूयते एव प्रत्ययसकारस्तु श्रूयते एव अतः पौंस्नः इति इष्टं रूपं सिद्ध्यति। केवलं नञ् प्रत्ययं कुर्मः तर्हि पुन्न इति पौन्न इति वा पौन्न इति वा अनिष्टं रूपं स्यात्। अत एव उभाभ्यां परतः नञेव न विहितः अतः स्त्रीपुंसाभ्यां नञ् भवनात् इति सूत्रं नोक्तं केवलं नञ् प्रत्ययः नोक्तः पौंस्तमिति रूपासिद्धिप्रसङ्गात् पौंस्नः इति रूपं न सिद्ध्येत् रूपासिद्धिप्रसङ्गात् रूपस्य असिद्धिप्रसङ्गात् नाम पुन्नः इति रूपं स्यात् अथवा पौन्नः इति रूपं स्यात् इति अनिष्टम् उत्पद्येत इति एकः अत्र विचारः। अनन्तरं
तत्र अग्रे कश्चन विचारः, अग्रिमविचारः अपि इदानीमेव तत्र वदति। कदाचित् तत्र क्लेशः स्यादेतत् एवमपि कदाचित् भवितुम् अर्हति, एवमपि वक्तुं शक्येत इति स्यादेतत्। एवमपि चिन्तयेत्, एवमपि भवितुम् अर्हति इति तत्र आशयः। किं तत् उभाभ्यामपि प्रकृतः अनेवास्तु। उभाभ्यामपि नाम स्त्रीपुंसाभ्याम् उत्सादिभ्योऽन्यति। इदानीं पूर्वमेव अञ् प्रत्ययः उक्तः खलु, सः अनेवास्तु तत्संयोगेन स्त्रीपुंसयोर्नुक् च इति नुगेव विधीयताम्। नाम सूत्रं किं करणीयं, तत्र स्त्रीपुंसयोर्नुक् च इति सूत्रं करणीयं। नाम अन्यप्रत्ययः पूर्वसूत्रेण करणीयः। अन्यप्रत्ययस्य अनुवृत्तिः भवति, उत्सादिभ्यो अन्यति सूत्रात् अन्यति अनुवर्तते। अतः तत्र अने अन्यप्रत्ययः अस्ति चेत् तत्र स्त्रीपुंसयोर्नुक् च इति सूत्रेण नुगागमः उच्यते। स्त्रीपुंसयोः नुगागमः। नुगागमः तत्र कित् अस्ति, कित् चेत् अन्तावयवो भवति। अतः स्त्रीपुंसयोर्नुक् च इति स्त्रीशब्दस्य नुगागमे स्त्रीण इति, पुनः तत्र पुंसशब्दात् नुगागमे पुंस न, पुंस न इति नुगागमः। अनन्तरं पुनः अन्यप्रत्ययः, अतः पौंस न इति सिद्ध्यति खलु। पौंस न इति स्तनयन इति सिद्ध्यति खलु इति तत्र उत्सादिभ्यो अन्यति सूत्रात् अन्यति अनुवर्त्यताम्। पुनः स्त्रीपुंसयोर्नुक् च इति सूत्रं क्रियताम्। नुगागमः एव विधीयताम्, स्त्रैणः पौंस्तः इति भवति खलु इति प्रश्ने न चैवं स्त्रैणः पौंस्तः इत्यत्र यजञोश्च इति लुक् प्रसङ्गः। एवं चेत् तत्र अग्रे यजञोश्च इति वर्तते। यजञोश्च इति सूत्रं तत्र अग्रे एव आगच्छति लुग् विधायकेषु। यः यन् प्रत्ययान्तः अन्य प्रत्ययान्तश्च शब्दः वर्तते, तदन्तात् तत्र लुक् भवति इति उक्तम्। यञोश्च इति सूत्रात्, सूत्रेण तत्र लुग् उक्तः, नाम अग्रे प्रत्ययस्य लुग् उक्तः यञोश्च इति सूत्रेण। यञन्तात् अञन्ताश्च अञन्ताच्च प्रातिपदिकात् तत्र लुक् भवति इति। तेन सूत्रेण लुक् भवति चेत् दोषः। अतः तत्र स्त्रैणानां सङ्घः इत्यादौ नाम लुक् प्रसङ्गः कुत्र इत्युक्ते, इदानीं स्त्रैणानां सङ्घः इति अस्ति, इत्यादौ सङ्घाङ्कलक्षणेषु इति अण् प्रसङ्गश्च इति तत्र विषयद्वयमुच्यते। यजनोश्च इति सूत्रेण लुक्, अनन्तरं तत्र स्त्रैणानां सङ्घः इति आवश्यकं तत् सूत्रं न प्राप्यते। स्त्रै तत्र यजनोश्च इति सूत्रस्य एवम् अर्थः। गोत्रे यद्यजन्तमजन्तं च तदवयवयोः एतयोः लुक् स्यात् तत्कृते बहुत्वे बहुत्वे इति अस्ति। अतः अपत्याद्यर्थेषु नाम गोत्रापत्यम् इत्याद्यर्थे तत्र यद् यजन्तम् अजन्तं च एतत् केवलम् अपत्यार्थे प्रवर्तते, गोत्राद्यपत्यार्थे एव प्रवर्तते, अन्यत्र नास्ति। तथापि तत्र अवयवयोः
नाम अण्यन्तावयवयोः लुक् स्यात्, एतयोः प्रत्ययोः यञयोः लुक् स्यात्। तत्कृते बहुत्वे, न तु स्त्रियाम् इति उक्तं, तत्कृते बहुत्वे बहुवचने एव। अतः तत्र स्त्रैणः पुंस्नः इत्यत्र यञयोश्च इति लुक् प्रसङ्गः। स्त्रैणानां सङ्घः इत्यादौ सङ्घाङ्कलक्षणेषु इति अण् प्रसङ्गश्च। यदा तत्र एवं क्रियते तर्हि उभयत्रापि गोत्रे इत्यनुवृत्ते एवम् इति न च वाच्यम् इति वदति। नाम स्त्रैणः पुंस्नः इत्यत्र यञयोश्च इति लुक्प्रसङ्गः इति पूर्वमुक्तं, तत् न भवति। स्त्रैणानां सङ्घः इत्यत्र सङ्घाङ्कलक्षणेषु च इति तत्र अण्प्रत्ययोऽपि न भवति। किमर्थम् इति चेत् उभयत्रापि, नाम सङ्घाङ्कलक्षणेषु इत्यत्र वा यञयोश्च इत्यत्र वा उभयत्रापि गोत्रे इत्यनुवृत्ते गोत्रापत्यमिति, तत्र स्त्रियाः गोत्रापत्यम् इति न भवति विग्रहः। अतः तत्र वसिष्ठस्य गोत्रापत्यम् इति वक्तुं शक्येत, उपगोः गोत्रापत्यम् इति वक्तुं शक्येत, परन्तु स्त्रियाः गोत्रापत्यम् इति तत्र वक्तुं न शक्यते। अतः उभयत्रापि सूत्रे तत्र गोत्रे इत्यनुवृत्तेः तत्र यञोश्च इत्यादिकं न भवति इति। यञोश्च वा अथवा सङ्घाङ्कलक्षणेषु च इति अण्प्रत्ययो वा न भवति। प्रवराध्यायप्रसिद्धं हि तत्र गोत्रम्। नाम गोत्रं नाम किम् इत्युक्ते तत्र प्रवराध्यायप्रसिद्धं नाम तत्र शाखादिकं भवति, परम्परा भवति, गुरुपरम्परा भवति। तत्र गोत्रप्रवरमिति उच्यते। श्रीमद्देवशाखा बोधायनसूत्रान्ताङ्गिरस इत्यादि तत्र गोत्रादिकं सर्वमुच्यते। अतः तत्र प्रवरादिकं भवति, तादृशं गोत्रं भवति चेदेव यञयोश्च इत्यादि सूत्राणि प्रवर्तन्ते। प्रकृते तावत् तत्र गोत्रं नास्ति। स्त्रियाः गोत्रापत्यम् एवं रूपेण वक्तुं न शक्यते। अतः यत्र उभयत्रापि गोत्रे इत्यनुवृत्तेः यञोश्च इति लुक् अपि न भवति, सङ्घाङ्कलक्षणेषु इति अण् प्रत्ययोऽपि न भवति। अन्यथा पौत्राः दौहित्राः इत्यत्रापि अञः लुक् स्यात्। अन्यथा पुत्रस्य पुत्रः एवं दुहितुः पुत्रः, पुत्रस्य गोत्रापत्यम् इति नास्ति एव, दुहितुः गोत्रापत्यम् इति नास्ति एव। नो चेत् यदि सर्वत्रापि लुक् भवति चेत् पुत्रस्य आपत्यम् इत्यर्थ पौत्रः इत्यर्थेपि तत्र अन्यप्रत्ययस्य लुक् स्यात्। एवं दौहित्राः इत्यत्रापि तत्र लुक् स्यात्। नाम यञोश्च इति सूत्रेण लुक् स्यात्। तदर्थं किमुच्यते इत्युक्ते तत्र गोत्रे इति अनुवृत्तिकारणेन यञोश्च इति सूत्रेण लुक् न भवत्येव इति तत्र तात्पर्यम्। अनृष्यानन्तर्ये बिदादिभ्योऽन्यति सूत्रमस्ति। तत्र बिदादिगणे पुत्रशब्दः अस्ति, एवं दुहितृशब्दः अस्ति। सूत्रसङ्ख्या 1106 तत्सूत्रमस्ति। अनृष्यानन्तर्ये बिदादिभ्योऽन्य बिदस्य गोत्रापत्यं वैदः। तत्र किं लिखितं, बिदादिगणस्थात् अनृषेः, नाम बिदादिगणे ये ऋषिवाचकाः सन्ति तेभ्यः एव गोत्रापत्ये अन्यप्रत्ययो भवति। तत्र ये अनृषिवाचकाः सन्ति, ऋषिवाचकाः न सन्ति, यथा पुत्रशब्दः ऋषिवाचकः नास्ति, दुहितृशब्दः ऋषिवाचकः नास्ति, परन्तु बिदादिगणे अस्ति, तत्र अन्यप्रत्ययो भवति अनन्तरापत्ये। नाम पुत्रस्य अपत्यं पुमान्, पुत्रस्य पुत्रः सः पौत्रो भवति, दुहितुः पुत्रः दौहित्रः भवति। अतः तत्र गोत्रापत्यमिति नास्ति, अनन्तरापत्ये इत्यर्थः।
एवञ्च तत्र स्त्री पुंवच्च इति न एतत् अग्रे व्याख्याने अन्यथा पौत्राः दौहित्राः इत्यत्रापि अञः लुक् स्यात्। यदि तत्र गोत्रापत्यम् इत्यर्थेव यदि लुक् न स्यात् अञञोश्च इति सूत्रेण तर्हि पौत्रः इत्यत्रापि अञ्प्रत्ययान्तशब्दः दौहित्रः इत्यत्रापि अञ्प्रत्ययान्तशब्दः तर्हि तत्र तदवयवयोः यञयोः नाम अञ्प्रत्ययस्य लुक् स्यात् तर्हि पौत्रः इति न श्रूयेत दौहित्रः इति न श्रूयेत बहुवचने तत्रापि अञः लुक् स्यात् एवञ्च नञ् स्नञ् ईकख्योस्तरुणतरुणानोपसङ्ख्यानमिति वार्तिके नञ् स्नञ् ग्रहणं विना अञन्तत्वादेव ङीप् सिद्ध्यति इति अपरमपि अनुकूलम् इति चेत् अत्र आहुः इदानीं यदि केवलं लुगागमं विधाय अथवा केवलं नञ् इति वा विधाय यदि अत्र कार्यं साध्यते तर्हि स्त्रीप्रत्ययप्रकरणे एकं वार्तिकमस्ति नञ् नञ् स्नञ् ईकक् ख्यूस्तरुण तलुनान उपसङ्ख्यानम् इति एतेभ्यः प्रत्यान्तशब्देभ्यः स्त्रियां ङीप् भवति अत एव स्त्रैणी पौंस्नी एवं रूपेण तत्र उक्तं बाहीकी एवं रूपेण तत्र नञ् स्नञ् इति द्वयोः अपेक्षा एव नास्ति यदि केवलं नञ् इति स्यात् अथवा स्त्रीपुंसयोर्नुक् इति यदि उच्येत तर्हि तत्र अनन्तत्वादेव नाम उत्सादिभ्यो सूत्रात् अन्यति अनुवर्तते इति उक्तं तर्हि तत्र अनन्तत्वादेव तत्र ङीप् सिद्ध्यति टिड्ढाणञ् इति सूत्रमस्ति अनन्तशब्दः अस्ति चेत् यथा औत्सी एवं रूपेण भवति तद्वत् स्त्रीलिङ्गे स्त्रैणी पौंस्नी इति अनन्तत्वादेव ङीप् प्रत्ययः सिद्ध्यति पुनः वार्तिके नञ् स्नञ् इति ग्रहणं व्यर्थं स्यात् तद् व्यर्थं सत् किं बोधयति इत्युक्ते अत्र सूत्रे तत्र अन्यति नानुवर्तते एवं केवलं स्त्रीपुंसयोर्निक् इत्यपि वक्तुं न शक्यते इति तात्पर्यम् इति चेत् अत्र आहुः एवं किञ्चित् तत्र समाधानमुक्तं नाम नञ् स्नञ् इत्येव वक्तव्यम् इति नाम स्त्रीपुंसयोर्लुक् इति वक्तुं शक्यते उत्सादिभ्यो सूत्रात् अनिति अनुवर्त्य अतः तत्र अवश्यं स्त्रीपुंसाभ्यां नञ् इत्येव वक्तव्यम् इति स्यादेतत् इति पक्षस्य आशयः तर्हि इदानीम् अपरमपि उच्यते अत्र आहुः इति पदेन नुकि पुनः दोषः कः नुकि नस्तद्धिते इति टिलोपः स्यात् नुगागमः भवति चेत् किं भवति नकारान्तशब्दो भवति नाम स्त्रीन् पुंस्न् इति नकारान्तशब्दो भवति नकारान्तशब्दः भवति चेत् तत्र नस्तद्धिते नान्तस्य भस्य टेर्लोपः स्यात् तद्धिते इति नकारान्तस्य भस्य लोपः स्यात् तद्धिते टेर्लोपः स्यात् नान्तस्य भस्य टेर्लोपः स्यात् तर्हि इदानीं स्त्री न इति स्त्रीन् इति अस्ति स्त्रीन् इति नान्तस्य भस्य टेः लोपः इत्युक्ते इन् इन् इत्यस्यैव स्त्रीन् इन् इत्यस्य लोपः स्यात् पुनः तत्र पौंस्न इत्यत्र यदि नुगागमः क्रियते तर्हि टेर् लोपः इत्युक्ते तर्हि पु केवल तत्र सम्पूर्णस्य नाम पुम् इति अनुस्वारं विहाय टेः अचां मध्ये अन्त्यः सः आदिः यस्य तर्हि ऊष्ण इत्यस्यैव लोपः स्यात् सम्पूर्णस्य टेः लोपः स्यात् अतः तत्र नुगागमः उच्यते चेत् नस्तद्धिते सूत्रेण टेर् लोपो भवति इति दोषः न चैवं नुगानर्थक्यम् न एवं तर्हि नान्तस्य पश्य टेर् लोपः स्यात् इति यदि उच्येत तर्हि नुगागमः अपि नश्यति खलु तर्हि नुगागमविधानसामर्थ्यात्
अत्र टेर् लोपः न भवति इति वक्तुं शक्नुमः खलु। नो चेत् नुगागमः व्यर्थः भवति खलु। इति चेत् तिलोपप्रवृत्त्या एव नुकः सार्थकत्वात्। तिलोपप्रवृत्त्या एव नुकः सार्थकत्वम्, अन्यत् प्रयोजनमेव नास्ति नुगागमस्य। तिलोपप्रवृत्त्या एव तस्य सार्थकत्वम् आगतम्। अतः तद् अनर्थक्यम् इति वक्तुं न शक्यते। तिलोपः प्रवर्तते इति कदा वक्तुं शक्यते? यदा नान्तत्वं भवति। नान्तत्वं केन? नुगागमेन। अतः नुगागमस्य प्रयोजनं नस्तद्धिते इति टिलोपप्रवृत्तिरेव। नो चेत् न नकारान्तम् नास्ति चेत् टिल्लोपस्य प्रवृत्तिरेव नास्ति, यतोहि नान्तत्वं न भवति। नान्तस्य भस्य टेर्लोपः स्यात् इति वक्तुं न शक्यते यदि नुगागमः न स्यात्। अतः तत्र नुगागमे कृते टिलोपस्य प्रवृत्तिः इत्येव नुगागमस्य प्रयोजनम्। नुगागमे कृते टेर्लोपः इति अस्ति, नाम नस्तद्धिते सूत्रेण टेर्लोपो भवति इति। परन्तु पूर्वपक्षिणा किम् उक्तं? नुगागमे कृते टेर्लोपो भवति चेत् नुगागमस्यापि लोपो भवति। तर्हि नुगागमम् उक्त्वा किं प्रयोजनम्? अतः नुगागमसामर्थ्यात् अत्र टेर्लोपो न भवति इति वदामश्चेत् तर्हि तस्य आनर्थक्यं नास्ति, नुगागमस्य सार्थक्यमस्ति। कथं सार्थक्यम् इति चेत् टिलोपप्रवृत्त्या एव तत् सार्थकं, नुगागमः सार्थकः। कथं चेत् नुगागमे कृतेव नान्तं भवति। नान्तं भवति चेत् तत्र टेर्लोपः प्राप्यते इति। टिलोपप्राप्तिरेव नुगागमस्य प्रयोजनम्। अतः प्रयोजनं नास्ति इति वक्तुं न शक्यते नुगागमस्य। अतः टिलोपप्रवृत्तेव नुकः सार्थकत्वात् इति। इदानीं यद्यपि स्त्रीशब्दे तस्य सार्थक्यं नास्ति, इदानीम् उच्यते नुगागमस्य सार्थक्यं तत्र नास्ति, यतोहि स्त्रीनु इति अस्ति। स्त्रीनु, यतोहि तत्र यस्येति च इत्यनेनापि ईकार ईकारलोपसम्भवात्। तत्र स्त्री इत्यत्र ईकारस्य लोपः भवति, परन्तु पुंस्न इत्यत्र तावत् यस्येति च इति लोपस्य प्रवृत्तिः नास्ति। परन्तु अत्र स्त्रीशब्दे तस्य सार्थक्यं नास्ति, नाम नुगागमस्य सार्थक्यं नास्ति। यतोहि तत्र यस्येति च इति सूत्रेण ईकारस्य लोपः प्रवर्तते, लोपसम्भवात्। तथापि श्रीः देवता अस्य श्रायं हविः इत्यत्र इव लोपात् परत्वात् वृद्धिः स्यात् इति। लोप नाम इदानीं स्त्रीन् इत्यवस्थायां यस्येति च इति लोपः करणीयो वा अथवा आदिवृद्धिः करणीया वा? यतोहि इदानीं तत्र अन्यप्रत्ययः अस्ति। अन्यप्रत्ययः अस्ति इति कारणेन ञित्वात् तद्धितेषु च मादेः इति वृद्धिः करणीया वा अथवा तत्र यस्येति च इति ईकारलोपः करणीयो वा इति चेत् लोपात् परत्वात्, यस्येति च इति लोपापेक्षया परत्वात् आदिवृद्धिः स्यात्। आदिवृद्धिः भवति चेत् किं भवति? स्त्रै न इति भवति। स्त्रै न। इदानीं नुकि तु टिलोपः प्रवर्तते इति स्त्रीशब्देऽपि नुकः सार्थक्यमस्तु। स्त्रीशब्दे इदानीं पुनः आदिवृद्धिः भवति चेत् स्त्रैन्, स्त्रैन् अ इति जातं। स्त्रैन् अ इति यदा भवति तदापि इदानीं नान्तत्वं प्राप्तं खलु। नान्तत्वं प्राप्तं चेत् पुनः टिलोपप्रवृत्तिः जाता। टिलोपप्रवृत्त्या एव तत् सार्थकं भवतु इति स्त्रीशब्दविषयेऽपि अस्य सार्थक्यं भवतु इति प्रश्नः। स्त्रीशब्देऽपि नुकः सार्थक्यमस्तु इति। तस्मात् नञ्स्नञाविति तु नञ्स्नञाविति यथा न्यासमेव स्वीकर्तव्यमिति। एवं रूपेण साहसकरणापेक्षया यदि नञ् भवति चेत् कः क्लेशः? सर्वं सुकरतया सिद्ध्यति। अतः नञ् इति यथा सूत्रमेव वरम् इति। अन्ये तु स्त्रीपुंसयोर्नुक्तैत्यस्तु आगमे अकारः विवक्षितः इति तत्र अन्ये केचन वदन्ति।
नाम आगमे अकारः विवक्षितः, नुगागमे तत्र अकारोऽपि भवति। नाम नु अ इति तस्य च यस्य च इति लोपे कृतेपि आगमे नुगागमः इत्युक्ते स्त्री अन इति तस्य च यस्येति च इति इति सूत्रेण लोपे कृतेपि स्थानिवत्वात् टिलोपः न भविष्यति। स्थानिवत्वात् नाम अकारस्य लोपः जातश्चेत्, यस्येति च इति सूत्रेण अकारस्य लोपः जातश्चेत् पुनः स्थानिवद्भावेन परनिमित्तः अचः आदेशः स्थानिवत् स्यात्। स्थानिभूताचः परत्वेन दृष्टस्य पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति तत्र स्थानिवद्भावः भवति चेत् यस्येति च इति सूत्रेण यः अकारः लुप्तः सः अकारः पुनः आयाति खलु इति। आयाति चेत् पुनः तत्र पूर्वस्य कार्यं न भवति, नाम टिलोपः न भविष्यति इति। कथमस्ति इति इदानीं स्थितिः स्त्रीपुंसयोर्नुक् च, नाम स्त्रीशब्दात् पुंसशब्दात् तत्र नुगागमः भवति। नुगागमे अकारः अपि विवक्षितः। नुगागमे अकारः अपि अस्ति। अकारः अस्ति इति कुत्र अस्ति? अग्रे तु अन्य प्रत्ययः अस्ति पूर्वम् इदानीम् अन् इति नाम स्त्री अन् इति चिन्तयन्तु। अतः पुंस् अन् इति वा चिन्तयन्तु। इदानीम् अन् इति अस्ति चेत् तर्हि तत्र यस्येति च इति सूत्रेण तत्र अकारस्य लोपः। अकारस्य लोपे कृते पुनः स्थानिवद्भावेन अकारः आगच्छति। अकारः स्थानिवत्वात् अकारः आगच्छति चेत् तत्र पुनः टिलोपो न भवति। नान्तस्य भस्य टेर्लोपः स्यात् इति उक्तं खलु, अतः टेर्लोपः न भविष्यति। एवञ्च टिड्ढाणन् इति सूत्रेणैव ङीप् सिद्धौ, टिड्ढाणन् इति सूत्रेणैव ङीप् सिद्धौ नञ्स्तनयोः उपाख्यानं मास्तु इति महदेवलाघवम् इत्याहुः। अन्ये केचन टिड्ढाणसूत्रेणैव नाम स्त्रीपुंसयोर्नुक् च पुनः तत्र अन्य इति भवति चेत् टिड्ढाणन् इति सूत्रेणैव ङीप् सिद्ध्यति। पुनः तत्र नञ् ईकख्यूस्तरणतल्नामपसङ्ख्यानम् इति वार्तिके नञ् स्नयोः ग्रहणं नावश्यकम्। नञ् स्तन् इति प्रत्ययोः ग्रहणं मास्तु इति महदेवलाघवमस्ति इति तत्र केचन विचारं कुर्वन्ति। परन्तु एतस्य सर्वस्य एषः विचारः तावदेव। परन्तु एतस्य सर्वस्यापेक्षया सूत्रे नञ् स्नञ् इति भवति चेत् सुलभतया तत्र सर्वं सिद्ध्यति इति आशयः। इदानीं मूलमस्ति वत्यर्थे न। वत्यर्थे नाम तेन तुल्यं क्रिया चेत् वतिः, स्त्रिया तुल्यम् इति अस्ति, पुंसा तुल्यम् इति अस्ति। अत्र तुल्यार्थः अपि धान्यानां भवने क्षेत्रे इत्यस्मात् पूर्वमेव अस्ति। अतः अत्र नाम तुल्यार्थेपि नञ् स्नञौ भवेताम् इति चेत् तत्र तेन तुल्यं क्रिया चेद्वतिः इति यः वतिप्रत्ययः वक्ष्यते तस्मिन् अर्थे अत्र स्त्रीपुंसाभ्यां नञ् स्नञौ न भवतः इत्यर्थः। नाम तेन तुल्यं क्रिया चेद् इत्यर्थे तत्र स्त्रीशब्दात् नाम स्त्रिया तुल्यं वर्तते पुंसा तुल्यं वर्तते इत्यर्थे तत्र यथा वतिप्रत्ययो भवति तद्वत् अत्र स्त्रीपुंसशब्दाभ्यां वत्यर्थे नञ् स्नञौ भवेताम्। नञ् स्नञौ भवतः खलु इति चेत् न वत्यर्थे न इति उक्तम्। कुतः कथं न भवति इत्युक्ते स्त्रीपुंवच्च इति सूत्रकारेणैव उक्तं। स्त्रीपुंवच्च तत्र पुंवद्भावः उक्तः, पुंवत् इति उक्तं। नाम पुंसातुल्यमित्यर्थे पुंवत् इति उक्तं। नो चेत् किं वक्तव्यमासीत्? पुंस्नः इति वक्तव्यमासीत्। स्त्री
पौंस्नः इति वक्तव्यमासीत्, परन्तु स्त्रीपौंस्नः इति नोक्तम्। अतः तत्र पुंस शब्दात् अथवा स्त्री शब्दात् वत्यर्थे नञ् न भवतः, अपि तु वत्यर्थे तु वतिप्रत्ययो भवति। अतः स्त्री पुंवच्च इति सिद्धम्। एतत्तु सूत्रकारेणैव बोधितमस्ति। नो चेत् पाणिनिः स्त्री पुंवच्च इति कथं वदति? स्त्री पुंस्नः इति वदेत्। स्त्री पुंस्नः इति नोक्तवान्। तर्हि तुल्यार्थे तेन तुल्यं क्रिया चेद्वतिः इति वत्यर्थे तत्र नञ् न भवतः, अपि तु वत्यर्थे वतिप्रत्ययो भवति। नाम तेन तुल्यं क्रिया चेदित्यर्थे वतिप्रत्ययो भवति स्त्रीपुंसाभ्यां, न तु स्त्रीपुंसाभ्यां नञ् इति। एवं तत्र इति ज्ञापकात्। अन्यथा पुंवदिति निर्देश अनुपपन्नः स्यात्। अन्यथा पुंवदिति निर्देशः एव अयोग्यः। न च पुंवदिति निर्देशः पुंशब्दाद् वत्यर्थे स्तन्यभावं ज्ञापयेत्। पुनः विचारः क्रियते बालमनोरमायां। न च पुंवदिति निर्देशः पुंसशब्दात् वत्यर्थे स्तन्यभावं ज्ञापयेत्, न तु स्त्रीशब्दात् नञभावमपि। अस्तु, इदानीं स्त्रीपुंवच्च इत्यत्र पुंवच्च इति पुंस् पुंसशब्दविषये उक्तं, स्त्रीशब्दविषये तु नोक्तं खलु। स्त्रीशब्दात् वत्यर्थे स्तन् प्रत्ययः भवितुं शक्यते खलु। पुंसशब्दात् नञ् प्रत्ययः स्तन् प्रत्ययः मा भवतु, परन्तु स्त्रीशब्दात् नञ् प्रत्ययस्तु भवितुं शक्यते खलु। इति पाणिनिना तावत् स्त्रीवत् इति नोक्तं, पुंवत् इति उक्तम्। अतः पुंसशब्दात् वत्यर्थे तत्र न भवति, स्नञ् प्रत्ययः न भवति इति वक्तुं शक्नुमः पाणिनेः सूत्रप्रामाण्येन। परन्तु स्त्रीशब्दात् तु भवितुं शक्यते वत्यर्थे नञ् प्रत्ययः इति चेत् न च वाच्यम्। एवं न वक्तव्यम्। किमर्थमिति चेत् नञ्स्नयोः एकसूत्रोपात्ततया वत्यर्थे स्नयभावे ज्ञापिते सति स्त्रीशब्दात् नञभावस्यापि लाभात् ज्ञापकस्य सामान्यापेक्षत्वात् तदुक्तं भाष्ये योगापेक्षं ज्ञापकं सूत्रापेक्षं ज्ञापकं सामान्यापेक्षं ज्ञापकम् इत्यर्थः। नाम यदि तत्र पुंसशब्दात् वत्यर्थे स्नञ् प्रत्ययो न भवति, स्त्रीपुंवच्च इति ज्ञापकादिति वदामश्चेत्, नाम स्त्रीशब्दात् नञ् प्रत्ययः भवितुं शक्यते इति चेत् न। यतोहि यदि पुंसशब्दात् वत्यर्थे स्नञ् न भवति, तर्हि स्त्रीशब्दादपि वत्यर्थे नञ् प्रत्ययो न भवति। किमर्थम् इति चेत् तत्र स्त्रीपुंसाभ्यां नञ् इति एकस्मिन्नेव सूत्रे आभ्यां शब्दाभ्याम् एतौ प्रत्ययौ उक्तौ। अतः एकः प्रत्ययः न भवति चेत् अपरोऽपि प्रत्ययः न भवति। यतोहि एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति अस्ति। तयोः एकवारमेव प्रवृत्तिः एकवारमेव निवृत्तिः। यदि एकः भवति अपरोऽपि भवति। यदि श्रीशब्दात् नञ् भवति पुंशब्दादपि स्तञ् भवत्येव। अतः एकस्मात् स्तञ् भवति अपरस्मात् नञ् न भवति इति वक्तुं न शक्यते इति तात्पर्यम्। अतः नञ्स्तनयोः एकसूत्रोपात्ततया, नाम नञ् इति द्वावपि प्रत्ययौ एकस्मिन्नेव सूत्र उपात्तौ उक्तौ। अतः वत्यर्थे यदि स्नञ् न भवति इति उच्यते। अतः वत्यर्थे यदि तत्र स्नञभावे ज्ञापिते, नाम स्त्रीपुंवच्च पुंवच्च पुंवत् इति पदेन, सूत्रे विद्यमानेन पदेन पुंसशब्दात् वत्यर्थे यदि स्नञभावः ज्ञाप्यते, तर्हि स्त्रीशब्दादपि सः नञभावमपि ज्ञापयति। यतोहि तत्र सामान्यापेक्षं ज्ञापकं तत्, विशिष्टापेक्षं ज्ञापकं न। नाम केवलं तत्र पुंवच्च इति अस्ति, अतः पुंशब्दादेव स्तञ् प्रत्ययो न भवति, अपि तु स्त्रीशब्दात् नञ् प्रत्ययः भवितुमर्हति इति वक्तुं न शक्यते। यतोहि एतत् ज्ञापकं यदस्ति, नाम स्त्री पुंशब्दात् वत्यर्थे स्तञ् प्रत्ययो न भवति, स्त्रीपुंच इति ज्ञापकादिति यः नियमः अस्ति, यद् ज्ञापकमस्ति, तत् केवलं पुंशब्दविषये एव न, अपि तु स्त्रीशब्दविषयेपि। कथं तत् इति चेत् प्रत्ययो द्वौ शब्दौ द्वौ एकस्मिन्नेव सूत्रे उक्तौ।
अतः एकस्मिन्नेव सूत्रे नञ् उपात्ततया तत्र स्त्रीशब्दात् नञ् न भवति। एवं पुंसशब्दादेव तत्र एतत् नञ् स्नञ् न भवति इति एवं रूपेण वक्तुं न शक्यते। नाम स्त्रीशब्दात् नञ् भवति, पुंसशब्दात् नञ् स्नञ् न भवति, एवं रूपेण एकत्र न भवति एकत्र भवति इति एवं रूपेण तत्र भेदभावः कर्तुं नैव शक्यते। यतोहि द्वावपि शब्दौ द्वावपि प्रत्ययौ एकस्मिन्नेव सूत्रे उपात्तौ गृहीतौ उक्तौ। अतः तत्र एकत्र यदि वत्यर्थे स्नञ् न भवति तर्हि अपरत्रापि तत्र नञ् प्रत्ययो न भवत्येव वत्यर्थे। अतः स्त्रीवत् पुंवत् इत्येव, स्त्रियातुल्यं स्त्रीवत्, पुंसातुल्यं पुंवदित्येव। अतः स्त्रियातुल्यं स्त्रैणः, पुंसातुल्यं पौंस्नः, एवं रूपेण तुल्यार्थे नाम वत्यर्थे तत्र नञ् न भवतः स्त्रीपुंवच्च इति ज्ञापकादिति तस्य तात्पर्यम्। एवमेव बालमनोरम तत्त्वबोधिन्यां वत्यर्थ इति स्त्रीपुंसाभ्यां नञ् वत्यर्थे न प्रवर्तेते इति सामान्यापेक्षं ज्ञापकमिति भावः। अत एव उदाहरति स्त्रीवदिति। आचत्वादिति चकारः नञ् त्वतलोः समावेशार्थः इति वक्ष्यति। आचत्वादित्यत्र यः चकारः अस्ति सः चकारः नञ् त्वतलोः समावेशार्थः, तत्र आचत्वादिति अस्ति। चकारः अपि अस्ति। चकारस्य किं प्रयोजनम् इति चेत् नञ् त्वतलोः समावेशार्थः। तेन स्त्रीत्वं स्त्रीता, पुंस्त्वं पुंस्ता इति रूपम्। नाम स्त्रीपुंसशब्दाभ्यां स्त्रीपुंसाभ्यां तत्र केवलं वतिप्रत्ययः एव न, अपि तु त्वतलवोऽपि भवितुम् अर्हतः। अतः चकारेण नञ् सह त्वतलोः अपि समावेशो भवति। नञ् प्रत्ययो अपि तत्र भवतः यथा स्त्रैणः पुंस्तः इति वत्, तथैव यथा स्त्री स्त्रीवत् पुंवत् इति यथा वत्यर्थे नञ् न भवतः, तथैव त्वतलर्थेपि नञ् न भवतः। अत एव स्त्रीत्वं पुंस्त्वम् इति उच्यते। नो चेत् तत्रापि स्त्रैणं पौंस्नम् इति उच्यते। अतः त्वतलोरपि समावेशः अत्र भवति, कुत्र नञ् न भवतः इत्यत्र। स्त्रीशब्दात् वत्यर्थे नञ् भवति, पुंशब्दात् वत्यर्थे स्नञ् भवति, स्त्रीपुंवच्च इति ज्ञापकात्। तद्वदेव आचत्वादिति चकारेण तत्र त्वतलौ अपि भवतः, स्त्रीशब्दात् पुंशब्दाच्च। अतः स्त्रीत्वं पुंस्त्वम् इति सिद्ध्यति। अन्यथा भावार्थे नाम स्त्रियाः भावः, पुंसः भावः इत्यर्थे तस्य भावस्तुतलो इति न स्यात्, अपि तु नञ् स्नञावेव स्याताम्। अतः अत्रापि यथा स्त्रीवत् पुंवत् इत्यत्र वति प्रत्ययो भवति, तद्वत् अत्रापि त्वतलौ भवतः। अतः स्त्रीत्वं पुंस्त्वम् इति सिद्ध्यति इति तात्पर्यम्। कोऽपि प्रश्नः अस्ति? आचार्य अयं विषयः कस्मिन् ग्रन्थे अस्ति? मूले अस्ति कः विषयः? आचत्वम् इत्यस्य ज्ञापकम्। तत्त्वबोधिन्याम्। तत्त्वबोधिन्याम् आचत्वादिति चकारः नञ् पतलोः समावेशार्थः इति वक्ष्यति। तेन स्त्रीत्वं स्त्रीता, त्वप्रत्यये स्त्रीत्वं तल् प्रत्यये स्त्रीता, एवं पुंस्त्वं पुंस्ता इति त्वतलोः अपि तत्र ग्रहणं भवति। केवलं अवगतम्? अवगतं, धन्यवादः। हम्म। अन्येषां? महोदय, हा, अत्र नुगागमे कृते यै इति यययोश्च इति सूत्रस्य कथं समन्वयः अत्र भवति नावगतं सम्यक्। इदानीं हम्म,
कुत्र तत्तु बालमनोरमायां वा? तत्त्वबोधिन्याम् इति मन्ये महोदय। यनिनोष्ट इति तत् बालमनोरमा तत्त्वबोधिनी। तदेव तत्त्वबोधिन्यां तत्र किमुक्तम् इदानीं स्त्रैणः स्त्रैणाः पौस्नाः इति स्त्रैणशब्दे पौस्तशब्दे नाम स्त्रियाः अपत्यं पुमांसः अथवा पुंसः अपत्यं पुमांसः इति अस्ति। तर्हि तत्र अन्यप्रत्ययः भवति, नुगागमः भवति चेत् न इति सिद्धं। नु अ न नाम स्त्रीशब्दात् नुगागमः पुनः अन्यप्रत्ययश्च, तर्हि न इति अस्ति। स्त्री न इति तत्र आदिवृद्ध्यादिकं भवति चेत् स्त्रैण इति रूपं तु सिद्ध्यति, परन्तु इदानीं तत्र यजनोश्च इति लुगपि स्यात् इति। लुक् प्रसङ्गः इति पूर्वपक्षः। कथं लुक् प्रसङ्गः इति चेत् इदानीं स्त्री न इति अस्ति, नाम अन्यप्रत्यये कृते तत्र यञन्तस्य अञन्तस्य यः अवयवः अन्यस्ति। इदानीं स्त्रैण अथवा पौंस्न इति शब्दे अञन्तः अस्ति खलु, अन्यप्रत्ययः अन्ते अस्ति, अतः अन्यप्रत्ययः पौंस्न एवं स्त्रैण इति अवयवः वर्तते। अवयवः अस्ति चेत् अवयवस्य तस्य लुक् भवति, तत्कृते बहुत्वे इति उक्तम्। नाम गोत्रे यद्यञन्तम् अञन्तञ्च तदवयवयोः यञयोः लुक् स्यात् तत्कृते बहुत्वे इति उक्तम्। अनन्तरं तु तिरस्क्रियते, यतोहि गोत्रे इति उक्तं तत्र। तत्र तु स्त्रियाः गोत्रापत्यं पुमांसः इति, पुंसः गोत्रापत्यं पुमांसः इति, तत्र ऋषिवाचकशब्दः एव गोत्रवाचको भवति। स्त्रीवाचकशब्दो वा पुंस्वाचकशब्दो वा तत्र ऋषिवाचको न भवति, गोत्रवाचको न भवति, अतः तत्र यञयोः लुक् नास्ति इति तदनन्तरमस्ति। परन्तु आदौ प्रश्नः कः, पूर्वपक्षिणः प्रश्नः कः इत्युक्ते अत्र पौंस्न स्त्रैण इति अन्यप्रत्यये कृते अञन्तावयवः अन्य लभ्यते, तदा तस्य लुक् स्यात् तत्कृते बहुत्वे। एवमेव पौंस्न इत्यत्रापि लुक् स्यात् इति तस्य तात्पर्यम्। परन्तु उभयत्रापि गोत्रे इत्यनुवृत्ते इति अग्रे अनन्तरं तु समाधानम् उक्तमेव। सामान्यतः तथा प्रश्नं पृष्टवान्। ययोश्च इत्यत्र अस्त्रियाम् इति अपि अनुवर्तते किल? सत्यं, स्त्रीलिङ्गे नास्ति खलु अत्र। तर्हि स्त्रियाम् इति शब्दात् न प्रवर्तते एव किल? कथं तर्हि प्रश्नः? न न न, स्त्रियाम् इत्युक्ते स्त्रीलिङ्गे इत्यर्थः। अत्र स्त्रीलिङ्गे नास्ति खलु, स्त्रियाः अपत्यं पुमांसः इति पुल्लिङ्गे एव विग्रहः क्रियते। पुंसः अपत्यं पुमांसः इति पुल्लिङ्गे एव विग्रहः क्रियते। स्त्री शब्दः अस्ति, परन्तु स्त्रीशब्दात् कस्मिन् अर्थे? पुल्लिङ्गे एव, न तु स्त्रियाम्। अवगतं महोदय। इदानीं गर्गस्य गोत्रापत्यं स्त्रियः, अपत्यम् इत्युक्ते केवलं पुमांसः भवेत् इति नास्ति खलु, स्त्रियः अपि भवितुमर्हन्ति, बालकाः भवितुमर्हन्ति, बालिकाः भवितुमर्हन्ति, परन्तु अत्र विग्रहः कृतः पुमांसः इति। पुमांसः इति कारणेन यञयोश्च इति सूत्रं प्रवर्तते, यतोहि न तु स्त्रियाम् इति उक्तम्। स्त्रीलिङ्गे तावत् तत्र नास्ति, पुल्लिङ्गे एव लुक्। अनन्तरम् अवगतम्? महोदय कविता गोत्रापत्यं भिन्नं भिन्नं। गोत्रापत्यम् इत्युक्ते तृतीयापत्यं भवति। अनन्तरापत्यम् इत्युक्ते इदानीं मम पुत्रः अस्ति, तर्हि सः अनन्तरापत्यं। मम पौत्रः अस्ति, सः अनन्तरापत्यं न, सः गोत्रापत्यं भवति। तृतीयम् अपत्यं
पौत्रप्रभृतिगोत्रम् इति अस्ति। अपत्यं पौत्रप्रभृतिगोत्रम्। अनन्तरापत्यं नाम साक्षात् मम पुत्रः, सः भवति अनन्तरापत्यम्, अविद्यमानम् अन्तरम्। इदानीं मम पिता अस्ति, पितुः कृते मम पौत्रः अनन्तरापत्यं न भवति, सः गोत्रापत्यमेव भवति। अपत्यं पौत्रप्रभृतिगोत्रम् इति। तृतीयं भवति सः गोत्रं, तृतीयप्रभृति। पुनः चतुर्थस्य कृते युवापत्यमिति उच्यते। जीवति तु वंशे युवा इति अग्रे आगमिष्यति। एवं तत्र भेदः अस्ति। ओके, तर्हि अवगतं सर्वैः? एकमेव सूत्रं एतावदस्ति। आचार्यः तस्मिन् विचारे यस्येति च इति सूत्रस्य प्रसङ्गः कथम् आयातः इति इतोपि न अवगम्यते मम। स्त्री नुगागमे कृते यस्येति च इत्यस्य प्रसक्तिः भवति वा? तत् कथं? कुत्र? इदम् अत्राहुः नुकि नस्तद्धिते इति टिलोपस्यात् आरभ्य यद्यपि स्त्रीशब्दे तस्य इत्युक्ते नुकः सार्थक्यं नास्ति, यस्येति च इत्यनेन अपि ईकारलोपसम्भवादिति। कथं तस्य सूत्रस्य प्राप्तिः इति न कुत्र बाल तत्त्वबोधिन्या। ईकारः लोप असम्भवात् इति खलु? यद्यपि स्त्रीशब्दे तस्य नुगागमस्य सार्थक्यं नास्ति, स्त्रीशब्दे तस्य यस्येति च इत्यनेन अपि ईकारलोपसम्भवात्। इदानीं स्त्री अ इति अस्ति, नाम अन्यप्रत्ययः नुगागमः। तर्हि स्त्रीशब्दे नुगागमः भावपक्षे, नाम इदं नञ् पक्षे उच्यते वा? यत् सूत्रे यथोक्तं पाणिनिमहर्षिभिः स्त्रीशब्दात् नी कृते तत्र यस्येति च इति ईकारलोपसम्भवति इति वा? न तत्र तु नास्ति। नाम टिलोपप्रवृत्त्यैव नुगः सार्थकत्वात् इति उक्तम्। नुकि नस्तद्धिते इति टिलोपः स्यात्, नुगागमे कृते नान्तस्य भस्य टेर्लोपस्य टिलोपः स्यात् इति उक्त्वा अनन्तरं पूर्वपक्षी वदति यदि तत्र टिलोपः स्यात् तर्हि नकारस्यापि लोपो भवति। टिलोपः इत्युक्ते तत्र इन् अन् किमपि अस्ति तस्य सर्वस्य लोपो भवति। सर्वस्य लोपो भवति चेत् पुनः नुगः अनर्थक्यमेव, नुक् सर्वथा व्यर्थो भवति इति चेत् पुनः किमुक्तं? टिलोपप्रवृत्त्यैव नुकः सार्थक्यम् इति उक्तम्। टिलोपप्रवृत्तिरेव नुकः सार्थक्यम्। नुक् टिलोपं प्रापयति। टिलोपः भवति इति वक्तुं तत्र नुगागमः आवश्यकः एव, यतोहि नान्तत्वं भवति। ततः नस्तद्धिते इति प्रवर्तते इति टिलोपप्रवृत्तिमात्रमेव नुगः टिलोपप्रवृत्तिमात्रेणैव नुगागमस्य सार्थक्यम् इति उक्त्वा यद्यपि स्त्रीशब्दे तस्य नुगागमस्य सार्थक्यं नास्ति। कथम् इति चेत् तत्र यस्येति च इत्यनेनापि ईकारलोपसम्भवात्। यस्येति च इति स्त्री नुगागमस्य सार्थक्यं नास्ति चेत् किं भवति? स्त्री खलु? यस्येति च इति कदा प्रवर्तते? अजादिषु प्रत्ययेषु एव। अजादिषु कप्रत्यय भसंज्ञा भवेत्। यजादिषु इत्युक्ते यकारादिः अथवा अजादिः भवेत्। यजादिः अकारादिः भवति चेदेव भसंज्ञा भवति, तदा एव ईकारस्य लोपः प्रवर्तते। नाम टिलोपप्रवृत्त्या एव नुकः सार्थक्यम् इति उक्तवान् खलु, तद् निराकरोति। टिलोपप्रवृत्त्यै एव नुकः सार्थक्यम् इति वदति,
इदानीं स्त्रीशब्दविषये तिलोपस्य प्रवृत्तिः नास्ति, यस्येति च इति ईकारलोपस्य प्रसक्तिः। यतोहि अत्र किमस्ति, इदानीं स्त्री नु हा टिलोपप्रवृत्तिः इति अत्र नास्ति, यतोहि स्त्री इति ईकारान्तमस्ति खलु। यत्र नकारान्तमस्ति तत्र न स्तध्यते इति वक्तुं शक्यते। यत्र तत्र अजन्त नास्ति। अकारान्तम् इकारान्तं वा अस्ति शब्दः, इदानीं पौंस् इत्यत्र तु यस्य इति प्रवृत्तिरेव नास्ति, प्रवृत्तिर्नास्ति। परन्तु स्त्रीशब्दे प्रवृत्तिरस्ति। अतः अत्र टिलोपप्रवृत्तिरेव नुगागमस्य प्रयोजनम् इति वक्तुं न शक्यते, यतोहि अत्र यस्येति च इति ईकारलोपस्यापि प्रवृत्तिः वक्तुं शक्यते। नाम नुगागमाभावे नुकि एवं अकृते यस्येति च इत्यनेन समानस्थितिः नाम ईकारस्य एवम् एवं सत्यं तदेव वक्तुं शक्यते। तद्विवक्षितम्। ओहो अस्तु, अधुना अवगम्यते। तद्विवक्षितम् धन्यवादः। सत्यं। अन्तः विचारः अस्ति तत्र। सम्यक् सम्यक् गृहीतम्। अस्तु, अनन्तरम् अस्तु तर्हि पुनः मङ्गलवासरे मेलिष्यामः। श्वः परश्वः प्रपरश्वः नास्ति, एतावत् यत् जातं पठन्तु। अतः प्रत्यक्षरं प्रतिपदं प्रतिवाक्यम् अस्माभिः इदानीम् एतावत्पर्यन्तम् अधीतमस्ति। अतः प्रायशः एवम् अध्ययनम् अध्यापनं कदाचित् अल्पमेव भवति, यतोहि मूलमात्रपठने एव अस्माकं महान् समयो गच्छति। यद्यपि तथापि इदानीं व्याख्यानसहितम् एकाक्षरमपि अत्यक्त्वा अस्माभिः पठ्यते। यावत् तद्भवति तावत् एवमेव अनुवर्तते। अनेन एतावदध्ययनेन प्रौढमनोरमापि अधीता भवति, लघुशब्देन्दुशेखरः अपि अधीतो भवति किञ्चिन् मात्रेण। एतावत्। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमामि।